शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तच्छनात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रप्रचण्डमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदी तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितितीर्ष्यतां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरः सुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। अज अथ पञ्चदशोऽध्यायः। श्रीशुक उवाच भरतस्यात्मजः सुमतिर्नाबाहितो यमु ह वाव केचित् पाशन्दिन ऋषभपदवीम् अनुवर्तमानं च अनार्य अवेदसमात्मानतां देवतां स्वमीनशया पापीयस्या कलौ कल्पयिष्यन्ति तस्माद् वृद्धसेनायां देवदाद् नाम पुत्रोऽभवत्। अध असुर्यां तत्तनयो भवद्युन्मनस्तदो धेनुमत्यां सुतः परमेष्टि तस्य सुवर्चलायां प्रतीक उपजातः। य आत्मविद्याम् आख्याय स्वयं संशुद्धो महापुरुषम् अनुस्मरार अप्रतीतात् सुवर्चयायां प्रतिहर्त्रादयस्त्रय आसन्निज्या कोविदाः सूनवः प्रतिहर्तुः स्तुत्याद् अजभूवान् मानाजनिषादां भूम्न ऋषिकुल्यायाम् उद्गीतस्ततः प्रस्तावो देवकुल्यायां प्रस्तावान् नियुत्सायां हृदयज आस्वीवद् विभुर्विभो रत्यां च पृदुषेण तस्मानक्त आकूत्यां जज्ञें नक्ताद्रुदिपुत्रो गयो जाजर्षिप्रवर उदारश्रव अजायद साक्षात् भगवतो विष्णोर्जगद्रिरक्षीक्षया गृहीत सत्त्वस्य कल आत्मवित्वत्वादिलक्षणेन महापुरुषदां प्राप्तः। स वै स्वधर्मेण प्रजापालन पोषण पीण उपलालन नानुशासन लक्षणेन इज्यादिना च भगवति महापुरुषे परावरे ब्रह्मणि सर्वात्मनार्पित परमार्थलक्षणेन ब्रह्मविचरणानुसेवया अपातिता भगवद्भक्तियोगेन च अभीक्ष्णश परिभवा अताति शुद्धमतिर् उपरतानाप्य आत्मनि स्वयम् उपलभ्यमान ब्रह्ममानुभावोऽपि निरभिमान एव अवनिम् अजूगुपत्। तस्येमां गादां पाण्डवेय पुराविद उपागयन्ति।
गयं नृभक्कप्रदियादिकर्मभिः यज्वाभिमानी बहुवर्धमप्तोक्ता समागतश्रीसदसस्पदिः सदां सत्सेवकोऽन्यो भगवत्कलामृते यमभ्यचिञ्जन् परया मुदा सदी सत्याशिषो दक्षकन्या सरिद्भिः यस्य प्रजानां दुदुहे दुराशिषो निराशिषो गुणवत्सनुदाकां चन्दांश कामस्य च यस्य कामान् दुदूहराजत्स्फुदतो बलिं नृपागा प्रत्यञ्जिदायुधिधर्मणेन विप्रा यदाशिषां षट्मशं परेत्य यस्याध्वरे भगवानध्वरात्मा मखो निमाद्यत्युरुसोमपीदे श्रद्धा विशुद्धाचलभक्तियोग समर्पिते ज्या फलमाजकार यत्प्रीणनात् बर्हिः देवरिङ्यक् मनुष्यवीरुतॄणाम् आविरिञ्जात् प्रीयेत सद्यः सख विश्वजीवः प्रीतस्वयं प्रीतिमगाग्रस्य गयाद्गन्द्यां चिदरदः सुगधीर् इति त्रयः पुत्राः बभूवुः चित्ररथात् ऊर्णायां समाड अनिजिष्ट तद उत्कलायां मरीचेर्बिन्दुमत्यां बिन्दुमान् उदपद्यत तस्मात् सरखायां मधुर्नाम अभवन्मदोः सुमनसि वीरव्रतस्ततो भोजायां मन्दुप्रमद्धु जज्ञादे मन्दो सत्यायां भौवनस्तदो दूषणायां त्वष्ट अजनिष्ट त्वष्टुर्विरोजनायां विरजो विरजस्य शतजितप्रवरं पुत्रशतं कन्या च विशूच्यां किल जातं तत्रायां श्लोकः प्रयव्रतं वंशमिमं विरञ्जश्चरमोद्भवः अकरोदत्यलं कीर्त्या विष्णुसुरगणं यदा इति श्रीमद्भगवते भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतवंशानुकीर्तनं नाम पञ्चदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।